लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम्। स्वामिये शरणमय्यप्पा। विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। स्वामिये शरणमय्यप्पा। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। स्वामिये शरणमय्यप्पा। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। स्वामिये शरणमय्यप्पा। पाण्ड्येशवंशतिलकं केरळे केळिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। स्वामिये शरणमय्यप्पा। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। स्वामिये शरणमय्यप्पा। शबरिगिरिनिवासं शान्तहृत्पद्महंसं शशिरुचिमृदुहासं श्यामलाम्बोधभासं कलितरिपुनिरासं कान्तमुत्तुङ्गनासं नतिनुतिपरदासं नौमि पिञ्चावतंसम्। स्वामिये शरणमय्यप्पा। शबरिगिरिनिशान्तं शङ्खकुन्देन्दुदन्तं शमधनहृदि भान्तं शत्रुपालीकृतान्तं सरसिजरिपुकान्तं सानुकम्पेक्षणान्तं कृतनुतविपदन्तं कीर्तयेऽहं नितान्तम्। स्वामिये शरणमय्यप्पा। शबरिगिरिकलापं शास्त्रवध्वान्तदीपं शमितसुजनतापं शान्तिहानैर्दुरापं करधृतसुमचापं कारणोपात्तरूपं कचकलितकलापं कामये पुष्कलाभम्। स्वामिये शरणमय्यप्पा। शबरिगिरिनिकेतं शङ्करोपेन्द्रपोतं शकलितदितिजातं शत्रुजीमूतपातं पदनतपुरहूतं पालिताशेषभूतं भवजलनिधिभूतं भावये नित्यभूतम्। स्वामिये शरणमय्यप्पा। शबरिविहृतिलोलं श्यामलोद्दारचेलं शतमखरिपुकालं सर्ववैकुण्ठबालं नतजनसुरजालं नाकिलोकानुकूलं नवमयमणिमालं नौमि निःशेषमूलम्।
ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಶಬರಿಗಿರಿಕುಟೀರಂ ಶತ್ರುಸಂಘಾತಘೋರಂ ಷಠಗಿರಿಶತಧಾರಂ ಷಷ್ಪಿತೇಂದ್ರಾದಿಶೂರಂ ಹರಿಗಿರೀಶಕುಮಾರಂ ಹಾರಿಕೇಯೂರಹಾರಂ ನವಜಲದಶರೀರಂ ನೌಮಿ ವಿಶ್ವೈಕವೀರಂ. ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಸರಸಿಜದಳನೇತ್ರಂ ಸಾರಸಾರಾತಿವಕ್ತ್ರಂ ಸಜಲಜಲಧಗಾತ್ರಂ ಸಾಂದ್ರಕಾರುಣ್ಯಪಾತ್ರಂ ಸಹತನಯಕಲತ್ರಂ ಸಾಂಬಗೋವಿಂದಪುತ್ರಂ ಸಕಲವಿಬುಧಮಿತ್ರಂ ಸನ್ನಮಾಮಃ ಪವಿತ್ರಂ. ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಓಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಅಸ್ಯ ಶ್ರೀಹರಿಹರಪುತ್ರಸಹಸ್ರನಾಮಸ್ತೋತ್ರಮಹಾಮಂತ್ರಸ್ಯ ಅರ್ಧನಾರೀಶ್ವರ ಋಷಿಃ ಅನುಷ್ಠುಪ್ ಛಂದಃ ಶ್ರೀಹರಿಹರಪುತ್ರೋ ದೇವತಾ. ಹ್ರಾಂ ಬೀಜಂ ಹ್ರೀಂ ಶಕ್ತಿಃ ಹೃಂ ಕೀಲಕಂ ಶ್ರೀಹರಿಹರಪುತ್ರಪ್ರಸಾದಸಿದ್ಧ್ಯರ್ಥೇ ಸಹಸ್ರನಾಮಜಪೇ ವಿನಿಯೋಗಃ. ಹ್ರಾಂ ಅಂಗುಷ್ಠಾಭ್ಯಾಂ ನಮಃ ಹ್ರೀಂ ತರ್ಜನೀಭ್ಯಾಂ ನಮಃ ಹೃಂ ಮಧ್ಯಮಾಭ್ಯಾಂ ನಮಃ ಹ್ರೈಂ ಅನಾಮಿಕಾಭ್ಯಾಂ ನಮಃ ಹ್ರೌಂ ಕನಿಷ್ಠಿಕಾಭ್ಯಾಂ ನಮಃ ಹ್ರಃ ಕರತಲಕರಪೃಷ್ಠಾಭ್ಯಾಂ ನಮಃ ಹ್ರಾಂ ಹೃದಯಾಯ ನಮಃ ಹ್ರೀಂ ಶಿರಸೇ ಸ್ವಾಹಾ ಹೃಂ ಶಿಖಾಯೈ ವಷಟ್ ಹ್ರೈಂ ಕವಚಾಯ ಹುಂ ಹ್ರೌಂ ನೇತ್ರತ್ರಯಾಯ ವೌಷಟ್ ಹ್ರಃ ಅಸ್ತ್ರಾಯ ಫಟ್ ಭೂರ್ಭುವಃ ಸುವರೋಮಿತಿ ದಿಗ್ಬಂಧಃ. ಧ್ಯಾನಂ ಆಶ್ಯಾಮಕೋಮಲವಿಶಾಲತನುಂ ವಿಚಿತ್ರವಾಸೋವಸಾನಂ ಅರುಣೋತ್ಪಲದಾಮಹಸ್ತಂ ಉತ್ತುಂಗರತ್ನಮಕುಟಂ ಕುಟಿಲಾಗ್ರಕೇಶಂ ಶಾಸ್ತಾರಂ ಇಷ್ಟವರದಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಶಿವಪುತ್ರೋ ಮಹಾತೇಜ ಶಿವಕಾರ್ಯಧುರಂಧರಃ ಶಿವಪ್ರದಃ ಶಿವಜ್ಞಾನಿ ಶೈವಧರ್ಮಸುರಕ್ಷಿತಃ ಶಂಖಧಾರಿ ಸುರಾಧ್ಯಕ್ಷಃ ಚಂದ್ರಮೌಲಿ ಸುರೋತ್ತಮಃ ಕಾಮೇಶಃ ಕಾಮತೇಜಸ್ವಿ ಕಾಮಾದಿಫಲಸಂಯುತಃ ಕಲ್ಯಾಣಃ ಕೋಮಲಾಂಗಶ್ಚ ಕಲ್ಯಾಣಫಲದಾಯಕಃ ಕರುಣಾಬ್ಧಿಃ ಕರ್ಮದಕ್ಷಃ ಕರುಣಾರಸಸಾಗರಃ ಜಗತ್ಪ್ರಿಯೋ ಜಗದ್ರಕ್ಷೋ ಜಗದಾನಂದದಾಯಕಃ ಜಯಾದಿಶಕ್ತಿಸಂಸೇವ್ಯೋ ಜನಾಹ್ಲಾದೋ ಜಿಗೀಷುಕಃ ಜಿತೇಂದ್ರಿಯೋ ಜಿತಕ್ರೋಧೋ ಜಿತದೇವಾರಿಸಂಘಕಃ ಜೈಮಿನ್ಯಾದಿಮುನಿಸ್ಸೇವ್ಯೋ ಜರಾಮರಣನಾಶಕಃ ಜನಾರ್ದನಸುತೋ ಜ್ಯೇಷ್ಠೋ ಜ್ಯೇಷ್ಠಾದಿಗಣಸೇವಿತಃ ಜನ್ಮಹೀನೋ ಜಿತಾಮೋಹೋ ಜನಕೇನಾಭಿಪೂಜಿತಃ ಪರಮೇಷ್ಠೀ ಪಶುಪತಿಃ ಪಂಕಜಾಸನಪೂಜಿತಃ ಪುರಹಂತಾ ಪುರತ್ರಾತಾ ಪರಮೈಶ್ವರ್ಯದಾಯಕಃ ಪವನಾದಿಸುರೈಃ ಸೇವ್ಯಃ ಪಂಚಬ್ರಹ್ಮಪರಾಯಣಃ ಪಾರ್ವತೀತನಯೋ ಬ್ರಹ್ಮ ಪರಾನಂದಃ ಪರಾತ್ಪರಃ ಬ್ರಹ್ಮಿಷ್ಠೋ ಜ್ಞಾನನಿರತಃ ಗುಣಾಗುಣನಿರೂಪಕಃ ಗುಣಾಧ್ಯಕ್ಷೋ ಗುಣನಿಧಿಃ
गोपालेनाभिपूजितः गोरक्षको गोधनश्च गजारूढो गजप्रियः गजग्रीवो गजस्कन्धो गभस्तिः गोपतिः प्रभुः ग्रामपालो गजाध्यक्षो दिग्गजेनाभिपूजितः गणाध्यक्षो गणपतिः गवाम्पतिरहर्पतिः जटाधरो जलनिभो जैमिन्यैरभिपूजितः जलन्धरनिहन्ता च शोणाक्षः शोणवाससः सुराधिपो शोकहन्ता शोभाक्षः सूर्यतेजसः सुरार्चितः सुरैर्वन्द्यः शोणाङ्गः शल्मलीपतिः सज्ज्योतिश्शरवीरघ्नः शरश्चन्द्रनिभाननः सनकादिमुनिध्येयः सर्वज्ञानप्रदो विभुः हलायुधो हंसनिभो हाहाहूहो मुखस्तुतः हरिर्हरप्रियो हंसो हर्यक्षासनतत्परः पावनः पावकनिभो भक्तपापविनाशनः भसिताङ्गो भयत्राता भानुमान् भयनाशनः त्रिपुण्ड्रधारी त्रिनयनः त्रिपुण्ड्राङ्कितमस्तकः त्रिपुरघ्नो देववरो देवारिकुलसंहृतः देवसेनाधिपस्तेजः तेजो राशिर्दशाननः दारुणो दोषहन्ता च दोर्दण्डो दण्डनायकः धनुष्पाणिः धराध्यक्षो धनिको धर्मवत्सलः धर्मज्ञो धर्मनिरतो धनुःशास्त्रपरायणः स्थूलकर्णस्थूलतनुः स्थूलाक्षो स्थूलबाहुकः तनूत्तमः तनुत्राणः तारकस्तेजसाम्पतिः योगीश्वरो योगनिधिः योगिनो योगसंस्थितः मन्दारवाटिको मत्तो मलयाचलवासभूः मन्दारकुसुमप्रख्यो मन्दमारुतसेवितः महाभासो महावक्षा मनोहरमदार्चितः महोन्नतो महाकायो महानेत्रो महाहनुः मरुत्पूज्यो मानधनो मोहनो मोक्षदायकः मित्रो मेवा महौजस्वी महावर्षप्रदायकः भाषको भाष्यशास्त्रज्ञो भानुमद्भानुतेजसः भवानीपुत्रकोऽभिषक् भवतारणकारणः नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः नेत्रत्रयो निषादज्ञो नानारत्नोपशोभितः रत्नप्रभो रमापुत्रो रमया परितोषितः राजसेव्यो राजधनो रणदोर्दण्डमण्डितः रमणो रेणुकासेव्यो रजनीचरदारणः ईशानैभराट्सेव्य ईषणात्रयनाशनः इडावासो हेमनिभो हैमप्राकारशोभितः हरिहरात्मजो हंसो हयग्रीवो हयप्रियः हाटकस्फटिकप्रख्यो हंसारूढेन सेवितः वनवासो वनाध्यक्षो वामदेवो वराननः वैवस्वतपतिर्विष्णुः विराड्रूपो विशालवान् वेणुनादो वरग्रीवो वराभयकरान्वितः वर्चस्वी विपुलग्रीवो विपुलाक्षो विनोदवान् वैणववनवासश्च वामदेवेन सेवितः वेत्रहस्तो वेषनिधिः वंशदेवो वराङ्गकः ह्रीङ्कारो ह्रीन्मनाहृषो हिरण्यो हेमसम्भवः हुताशो हुतनिष्पन्नो हुङ्कारकृतिसुप्रभुः हव्यवाहो हव्यकरश्च अट्टहासो पराहतः
अणुरूपो रूपकरश्च अजरोतनुरूपकः हंसमन्त्रश्च हुतभुक् हेमाम्बरसुलक्षणः नीपप्रियो नीलवासाः निधिपालो निरातपः क्रोडहस्तस्तपस्त्राता तपोरक्षस्तपाह्वयः मूर्धाभिषक्तो मानधनो मन्त्ररूपो मृडो मनुः मेधावी मेधसो मुष्णुः मकरो मकरालयः मार्ताण्डो मञ्जुकेशश्च मासपालो महौषधिः श्रोत्रियः शोभमानश्च सविता सर्वदेशिकः चन्द्रहासः शमः शक्तः शशिभासः समाधिकः सुदन्तः सुकपोलश्च षड्वर्णः सम्पदोऽधिपः गरलः कालकण्ठश्च गोनेता गोमुखप्रभुः कौशिकः कालदेवश्च क्रोशकः क्रौञ्चभेदकः क्रियाकरः कृपालुश्च करवीरकरोरुहः कन्दर्पदर्पहारी च कामदाता कपालकः कैलासवासो वरदो विरोचनो विभावसुः बभ्रुवाहो बलाध्यक्षो फणामणिविभूषणः सुन्दरः सुमुखः स्वच्छः सभासञ्च सभाकरः शरानिवृत्तः शङ्काप्तः शरणागतपालकः तीक्ष्णदंष्ट्रो दीर्घजिह्वः पिङ्गलाक्षः पिशाचः अभेद्यश्चाङ्गदाढ्यश्च भोजपालेऽथ भूपतिः गृध्रनासो विषह्यश्च दिग्देहो दैन्यदाहकः बडबापूरितमुखो व्यापको विषमोचकः हसन्तः समरक्रुद्धः पुङ्गवः पङ्कजासनः विश्वदर्पो निश्चिताज्ञो नागाभरणभूषितः भरतो भैरवाकारो भरणो वामनक्रियः सिंहास्य सिंहरूपश्च सेनापतिः सकारकः सनातनः सिद्धरुचिः सिद्धधर्मपरायणः आदित्यरूप आपद्घ्नः अमृताम्भोधिवासभूः युवराजो योगिवर्य उषस्तेजा उडुप्रभः देवादिदेवो दैवज्ञः ताम्रोष्ठस्ताम्रलोचनः पिङ्गलाक्षः पिञ्छचूडः फणामणिविभूषितः भुजङ्गभूषणो भोगो भोगानन्दकरो भयः पञ्चहस्तेन सम्पूज्यः पञ्चबाणेन सेवितः भवः शर्वो भानुमयः प्राजापत्यस्वरूपकः स्वच्छन्तः छन्दशास्त्रज्ञो दान्तो देवमनुप्रभुः दशभुक् च दलाध्यक्षो दानवानां विनाशनः सहस्राक्षशतनिष्पन्नः शतानन्दः समागमः गरुडाद्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः गण्डकावासो गोमेधो गोकुलैः परिवारितः परिवेशः पदज्ञानी प्रियङ्गुद्रुमवासकः गुहावासो गुरुवरो वन्दनीयो वदान्यकः वृत्ताकारो वेणुपाणिः वीणादण्डधरो हरः हैमिल्यो होतृसुभगो हौत्रज्ञश्चौजसाम्पतिः पवमानः प्रजातन्तुप्रदो दण्डविनाशनः निमील्यो निमिषार्धज्ञो निमिषाकारकारणः लिगुडाभो लिडाकारो लक्ष्मीवन्द्यो वरप्रभुः इडाज्ञः पिङ्गलावासः सुषुम्नामध्यसम्भवः भिक्षाटनो भीमवर्चा वरकीर्तिः सभेश्वरः वाचातीतो वरनिधिः परिवेत्ता प्रमाणकः
अप्रमेयो निरुद्धश्च अनन्तादित्यवर्चसः वेषप्रियो विषग्राहो वरदानकरोत्तमः विपिनो वेदसारश्च वेदान्तैः परितोषितः वक्रागमो वक्रवाचो बलदाता विमानवान् वज्रकान्तो वंशवरो वटुरक्षाविशारदः वप्रकीडो विप्रपूज्यो वेलारशिश्चलालकः क्रोडास्यः क्रोडनेत्रश्च कोलाहलः कपालभृत् कञ्जरीटो मञ्जुवासाः क्रियमाणः क्रियाप्रदः क्रीडानाथः कीलहस्तः क्रोशमानः कुलान्तकः खनको होतृभागश्च खवासः खचरः खगः गणको गुणनिर्दुष्टो गुणत्यागः कुशाधिपः पाटलः पत्रधारी च पलाशः पुत्रवर्धनः पितृसच्चरितः पेष्टुः पापभस्मा पुनः शुचिः फालनेत्रः फुल्लकेशः फुल्लपल्हारभूषितः फणिसेव्यः पट्टभद्रः पटुर्वाग्मीवयोधिकः चोरनाट्यः चोरवेषः चोरघ्नः चौर्यवर्धनः चञ्चलाक्षश्चामरको मरीचिर्मन्दगामिकः मृडाभोमेशवाहश्च मैथिल्यो मोचको मनः मनुरूपो मन्त्रदेवो मन्त्रराशिर्महादृढः स्थूपिज्ञो धनदाता च देववन्द्यश्च तारणः यज्ञप्रियो यमाध्यक्षो इभक्रीड इभेक्षणः दधिप्रियो दुराधर्षो दारुपालो दनुजः दामोदरो दामधरो दक्षिणामूर्तिरूपकः शचीपूज्यः शङ्खकर्णः चन्द्रचूडो मनुप्रियः गुडरूपो गुडाकेशः कुलधर्मपरायणः कालकण्ठो गाढनेत्रो गोत्ररूपः कुलेश्वरः आनन्दभैरवाराध्यो हयभेदफलप्रदः दध्यन्नासक्तहृदयो गुडान्नप्रीतमानसः घृतान्नासक्तहृदयो गौराङ्गो गर्वभञ्जकः गणेशपूज्यो गहनो गणानां पतिगर्जितः चद्महीनः शशिरदः शत्रूणां पतिरङ्गिराः चराचरमयः शान्तः शरभेशः शतातपः वीराराध्यो वक्रगमो वेदाङ्गो वेदसञ्चरः पर्वतारोहणः पूषा परमेशः प्रजापतिः भावज्ञो भवरोगघ्नो भवसागरतारणः चिदग्निदेहश्चिद्रूपः चिदानन्दश्चिदाकृतिः नाट्यप्रियो नरपतिः नरनारायणार्चितः निषादराजो निहारो नेष्टानिष्ठुरभाषणः निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः सिंहाक्षः सर्वविघ्नेशः सामवेदपरायणः सनकादिमुनिध्येयः शर्वरीशः षडाननः सुरूपः सुलभः स्वर्गः शचीनाथेन पूजितः काकिनः कामदहनो दग्धपापोधराधिपः दामग्रन्थीशतस्त्रीशः तन्त्रीपालश्च तारकः ताम्राक्षः तीक्ष्णदंष्ट्रश्च तिलभोज्यः तिलोदरः माण्डुकर्णो मृडाधीशो मेरुवर्णो महोदरः मार्ताण्डभैरवाराध्यो मणिरूपो मरुद्वहः माशप्रियो मधुपानो मृणालो मोहिनीपतिः महाकामेशनयनो माधवो मदगर्वितः
मूलाधाराम्बुजावासो मूलविद्यास्वरूपकः स्वादिष्ठानमयस्वस्थः स्वस्तिवाक्यस्त्रुवायुधः मणिपूराब्जनिलयो महाभैरवपूजितः अनाहताब्जरसिको ह्रीङ्काररसपेशलः भ्रूमध्यवासो भ्रूकान्तो भरद्वाजेन पूजितः सहस्राराम्बुजावासः सविता सामवाचकः मुकुन्दश्च गुणातीतो गुणपूज्यो गुणाश्रयः घन्यश्च घनभृद्दाहो घनदानकराम्बुजः महाशयो महातीतो मायाहीनो मदर्चितः माठरो मोक्षफलदो मद्वैरिकुलनाशनः पिङ्गलः पिञ्छचूडश्च पिशिताशपवित्रकः पायसान्नप्रियः पर्वपक्षमासविभाजकः वज्रभूषो वज्रकायो विरिञ्चो वरवक्षसः विज्ञानकलिकाबृन्दो विश्वरूपप्रदर्शकः दम्भग्नो दमघोषघ्नो दासपालः तपौजसः